पूर्वे प्रथम सहस्रे देवशायवोन्नमर्णेवो वसर्षिता गोपालिकिलासुदे सर्वथ पूर्व या परिणीताः परापुष्पायाश्च पुष्पिणीः प्रसुतास्तान् ओम गन्तुं हरससेतान्दार्थे स्वानि सर्वदावगानं भागं चित्रमीहि पूर्णादर्भि परापद पूर्णापद रापदास्ते विग्रहणावैर्मूर्जं सुदर्शकोय ब्रह्मणान्तः साक्षात् तेजमस्मिहे देवोत्तरस्मात् प्रमोषि शरणम् आवाहयामि भुवः स्वाहावरुणमावाहयामि भूर्भुवः स्वाहा वरुणं साङ्गं सपरिवार सायं ऋग्णावाहयामि स्थापयामि पूजयामि महादेवपदारार्थे गन्धाकृतपत्रपुष्पाणि समर्पयामि नमस्करोमि नमस्कारमुखे विष्णुमुखे दशमाश्रः ब्रह्मा मध्ये मार्गणा सुधा सर्वे सर्वदीपाः सुन्दरा सामवेदो हितप्रणः सर्वे गलना सुधारता आयुधे सावित्री गान्धी पुष्टिकरी भागो कांदर्धं दुर्दक्षेकार सर्वे समुद्रा सर्वतीर्थां कांदर्धं आयान्तु मम कांदर्धं दुर्दक्षेकार देवदानव संवादे मध्यमाने महोदधौ उत्पन्नो जुदाकुम्भो विदुरो विष्णुः सन्तो ये सर्वतीर्थानि देवा सर्वे परिस्थिताः विष्णन्ति भूतानि त्वयिप्राणा प्रतिष्ठिताः स्वस्यं त्वमेवास्य विष्णुस्त्वं प्रजापतिः आयुर्यावसवो रुद्रा विश्वे देवाः वैत्रकाः वैनिष्ठं सर्वेऽपि यत् कामफलप्रदाः कर्तुमेह जलोद्भवाः देव प्रसन्नो भव सर्वदा प्रार्थना पूर्वक नमस्कार समर्पयामि अनिल मंडपदार मुक्त देवता ब्रह्म ज्ञानं प्रथमं पुरस्तात् द्वितीय बृहस्पतो वेदावः ब्रह्मणे नमः ब्रह्माणम् आवाहयामि सोमम् आवाहयामि ईशानम् आवाहयामि इन्द्रम् आवाहयामि अग्निम् आवाहयामि यमम् आवाहयामि वरुणाय नमः आवाहयामि राजमावाहयामि वसून् आवाहयामि एकादशरुद्रान् आवाहयामि बालराजित्यान् आवाहयामि अश्विभ्यान् नमः आवाहयामि विष्णान् देवान् आवाहयामि सप्तयक्षान् आवाहयामि भूतनाथान् आवाहयामि मन्नवाप्सरसः आवाहयामि स्कन्दम् आवाहयामि नन्दीश्वरम् आवाहयामि शूलम् आवाहयामि महाकालम् आवाहयामि दक्षम् आवाहयामि दुर्गाम् आवाहयामि विष्णुम् आवाहयामि शिवाम् आवाहयामि रोगान् आवाहयामि गणपतिम् आवाहयामि आदित्यो नमः अपः आवाहयामि मरुतः आवाहयामि भूम्यै नमः भगायतीः आवाहयामि सागरान् आवाहयामि भैरवे नमः भैरम् आवाहयामि राम आवाहयामि शूलम् आवाहयामि वज्राय नमः शक्तये नमः दण्डाय नमः खड्गाय नमः पाशाय नमः अंकुशाय नमः गौतमाय नमः भरद्वाजाय नमः विश्वामित्राय नमः कश्यपाय नमः जमदग्नये नमः वसिष्ठाय नमः अत्रये नमः अरुन्धत्यै नमः ब्राह्म्यै ऐन्द्रै नमः कौमार्यै नमः ब्राह्म्यै नमः वैष्णव्यै नमः वारायै नमः चामुण्डायै नमः वैष्णव्यै नमः वैनायक्यै नमः अष्टाङ्गभैरवाय नमः गुरुभैरवाय नमः चण्डभैरवाय नमः क्रोधभैरवाय नमः उन्मत्तभैरवाय नमः कपालभैरवाय नमः भीषणभैरवाय नमः संहारभैरवाय नमः स्थापयामि पूजयामि रुद्राय नमः शर्वाय नमः